सर्वेभ्यो नमस्कारः। पीताम्बरं करविराजितशङ्खचक्रकौमोदकी सरसिजं करुणासमुद्रं राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। अष्टमस्य दशकस्य त्रयोदशः श्लोकः, अन्तिमः श्लोकः। अस्मिन् परात्मन् ननु पाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमा मम रोगराशिं निरुन्धि वातालयवास विष्णो। पदच्छेदः। अस्मिन् परात्मन् ननु पाद्मकल्पे त्वम् इत्थम् उत्थापितपद्मयोनिः अनन्तभूमा मम रोगराशिं निरुन्धि वातालयवास विष्णो। अन्वयः। ननु परात्मन् वातालयवास विष्णो अस्मिन् पाद्मकल्पे इत्थम् उत्थापितपद्मयोनिः अनन्तभूमा त्वं मम रोगराशिं निरुन्धि। एवं भगवन्नाभिकमले ब्रह्मणः प्रादुर्भावं वर्णयित्वा अनन्तरं कविः प्रार्थयते। ननु अयं संबोधने आमन्त्रणे ननु परात्मन्, हे परमात्मन्, हे परमात्मस्वरूप परब्रह्मस्वरूप जगत्कारणभूत वातालयवास गुरुपवनपुरवास विष्णो सर्वव्यापिन् त्वं मम रोगराशिं निरुन्धि। किं विधः त्वम् अस्मिन् पाद्मकल्पे इत्थम् उत्थापितपद्मयोनिः अनन्तभूमा त्वं मम रोगराशिं निरुन्धि। अस्मिन् पाद्मकल्पे, पाद्मे कल्पे ब्रह्मणः आधारभूतस्य दिव्यपद्मस्य उद्भवहेतोः पद्मसम्बन्धिनि कल्पे। पाद्मकल्पे भगवतः नाभिरन्ध्रात् किञ्चन दिव्यपद्मम् उदञ्चितम् इति ज्ञातम्। तस्मिन् सरोजे विधिः आविरासीत् इत्यपि ज्ञातम्। अस्मिन् पाद्मकल्पे इत्थम् अनेन प्रकारेण उक्तप्रकारेण उत्थापितपद्मयोनिः, उत्थापितः सृष्टः प्रकाशितः पद्मयोनिः, पद्मं योनिः यस्य सः पद्मयोनिः ब्रह्मा, उत्थापितः पद्मयोनिः येन सः उत्थापितपद्मयोनिः, प्रबोधित विधिः सः कः? विष्णुः। पुनः अनन्तभूमा, अनन्तः अपरिच्छिन्नः भूमा महिमा यस्य सः अनन्तभूमा, अपरिच्छिन्नमहिमा, अपरिच्छिन्न माहात्म्यशाली त्वं भगवान् विष्णुः मम अनन्यशरणस्य मम रोगराशिं निरुन्धि। रोगाणां राशिं, रोगसमूहं, बाह्यानां वातादीनाम् आभ्यन्तराणां रागादीनां च रोगाणां समूहं मम दुष्कृतैः इतः परम् आगच्छन्तं व्याधि निवहमपि निरुन्धि, निवारय। निपूर्वकात् रुधिर् आवरण इत्यस्मात् लोट्लकारे परस्मैपदे मध्यमपुरुष एकवचनं रूपम्। ब्रह्मणः आधारभूतस्य दिव्यपद्मस्य उद्भवात् हेतोः अस्मिन् पाद्मकल्पे एवं प्रबोधित विधिः उत्थापित पद्मयोनिः
अपरिच्छिन्नमहिमा अनन्तभूमा भगवान् विष्णुः अनन्यशरणस्य स्वस्य रोगराशिं निवारयतु इति कविः प्रार्थयते इति सारः। अष्टमस्य दशकस्य श्लोकाः भिन्नेषु वृत्तेषु सन्ति। प्रथमश्लोकः शालिनीवृत्ते निबद्धोऽस्ति। प्रतिपादम् 11 अक्षराणि सन्ति। शालिनीवृत्ते लक्षणं मातौ गौ चेच्छालिनी वेदलोकैः। इतोपि एकं लक्षणमस्ति। शालिन्युक्ता मुक्तौ तगौ गोब्धिलोकैः। शालिनीवृत्ते मगणः तगणः तगणः गुरुद्वयं भवति। यतिः वेदलोकैः अथवा अब्धिलोकैः वा, अर्थात् चतुर्थ अक्षरानन्तरं यतिः भवति। ततः सप्तम अक्षरानन्तरम् अर्थात् पादान्ते यतिः भवति। चत्वारः वेदाः सन्ति। सप्त लोकाः प्रसिद्धाः। पश्चात् श्लोकत्रयं वसन्ततिलकावृत्ते अस्ति। पञ्चमश्लोकः उपेन्द्रवज्रा वृत्ते लक्षणम् उपेन्द्रवज्रा जतजास्ततो गौ जगणः तगणः जगणः गुरुद्वयम्। तदनन्तरं पञ्चश्लोकाः उपजाति वृत्ते। एकस्मिन्नेव श्लोके वृत्तयोः सम्मिश्रणम् उपजातिः इति कथ्यते। एषु श्लोकेषु इन्द्रवज्रा उपेन्द्रवज्रयोः मिश्रणमस्ति। इन्द्रवज्रा चेत् तगणः तगणः जगणः गुरुद्वयम्। प्रथमवर्णे एव भेदः उपेन्द्रवज्रातः, अन्यत् सर्वं समानमस्ति। 11 श्लोकः उपेन्द्रवज्रावृत्ते। पश्चात् श्लोकद्वयम् उपजाति वृत्ते निबद्धोऽस्ति। पुनः श्लोकं पठामः। अस्मिन् परात्मन् ननु पाद्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमा मम रोगराशिं निरुन्धि वातालय वासविष्णो इति प्रलय जगत्सृष्टिप्रकारवर्णनम् अष्टमं दशकं सत्रिकम्। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। धन्यवादः।